पातु वो यस्या जगाकलापे स्थितः शाङ्कः स्फुटहर्गोरः नीलोत्पलानामिव नालपुञ्ज निद्रायमाण शरदीव असुरे जगत्सि सृक्षा प्रलय क्रियाविधौ प्रयत्नमुन्मेष निमेष विभ्रमम् वदन्ति यस्ये क्षणलोलपक्ष्मणा पराय तस्मै परमेष्टिने नमः। व्योम्निव नीरदभरसरसिव वीचि व्यूह सहस्रमहसिव सुधांशुधा यस्मिन्निदं जगदुदेति चलीयते च तच्छाम्भवम् भवतु वैभवमृद्धये यः कन्दुकैरिव पुरन्दर पद्म सद्म पद्मापति प्रभृतिभिः प्रभुर्प्रमेयः खेलत्यनङ्ग महिमा सहिमाद्रिकृत्या कान्तः कृतां तदनुगो कलयत्वघं भवः। दिशात् शीतकिरणाभरण शिवम् वो यस्योत्तमाङ्गभुवि विस्फुरदुर्निपक्षा हसीव निर्मले शशाङ्ककलामृणालकन्दार्थिनि सुरसरिन्नभतः पतात्। इति पशुपतिस्तोत्रं सम्पूर्णम्। इति पशुपतिस्तोत्रम्